संस्कृत साहित्यिकः पद्मश्रीः रमाकांत शुक्लवर्यः यः भातिमे भारतम् इत्येतादृशम् अतुल्यं काव्यं प्रणीतवान्। अथ पद्मश्री भागीरथ प्रसाद त्रिपाठी वागीश शास्त्री अपि यः अनेकान् विशेषतः वैदेशिकान् अपि संस्कृतम् अध्यापितवान्। सः अपि नातिचिरमेव पञ्चत्वे विलीनः। सुख्याता पॉप संगीत गायिका मैडोना अपि तस्मात् संस्कृत श्लोकानां शुद्धोच्चारणम् अधीतवती। नीतीश वार्तावल्याः सौभाग्यवशात् विगते काले उभाभ्यां सह संवादार्थम् अस्माभिः अवसरः अधिगतः आसीत्। नूनं विद्वद्वर्ययोः अतुल्य ग्रंथ प्रणयनादि कार्याणि वयं पुनः एकवारं स्मरामः एतेन प्रतिवेदन विशेषेण। भाति मे भारतम् भूतले भाति मे नारतम् भारतम् भाति मे भारतम् इति भारत भारती समर्चना परस्य काव्यस्य प्रणेतुः अहम् स्वतंत्रता भणामि भारत जनताहम् स्वतंत्रतायाः स्वर्ण जयंती लोकतंत्रेस्मिन् इत्येताभिः गीतिकाभिः राष्ट्रचेतना प्रसारण परस्य महाकवेश्च डॉक्टर रमाकांत शुक्लस्य यशः शरीरं सहृदयानां स्मृतिपथे स्थास्यति इति ध्रुवम्। आधुनिक संस्कृत काव्य कौमुदी प्रसारकस्य श्रग्विणी राजराजस्य एकाशीति वर्षीयस्य डॉक्टर रमाकांत शुक्लवर्यस्य सर्वाधिकः मन्द्रः उद्दात्तस्वरश्च मौनं जातः तस्य आकस्मिक दिवप्रयाणेन। अनेन संस्कृत परिरक्षायै कृता आसीत् देववाणी परिषदः स्थापना। संस्कृत विदुषां सत्काराय पंडित राज जगन्नाथ महोत्सवः अपि तेन आरब्धः। सहैव आधुनिक संस्कृत साहित्यस्य समुत्कर्षाय आरब्धा आसीत् अर्वाचीन संस्कृतम् इति संस्कृत पत्रिका प्रायः 45 वर्ष पूर्वम्। प्रधानमन्त्रिणा श्री नरेन्द्र मोदिना डॉक्टर रमाकांत शुक्लस्य आकस्मिक निधने शोकं प्रकाशयता स्वकीये संदेशे लिखितं यत् संस्कृत हिंदी साहित्य जगति अमूल्य योगदानार्थं डॉक्टर रमाकांत शुक्लवर्याणां देहावसानेन अत्यंतं दुःखं जातम्। शोकस्य अस्य अवधौ तेषां परिजनान् प्रशंसकान् प्रति मदीयाः गभीराः संवेदनाः। ओम शांति ही। डॉक्टर रमाकांत शुक्लस्य हिंदी संस्कृत भाषयोः साहित्यिक समृद्धये अद्वितीयायै सेवायै च भारत प्रशासनेन एतस्मै राष्ट्रपति सम्मान प्रमाणपत्रं पद्मश्री ही साहित्य अकादमी चेति बहुमानानि आसन प्रदत्तानि। वाग्योग कुंडलिनी इत्यस्य आविष्कारकः विदेशेषु संस्कृत शास्त्राणां विस्तारकः दुर्लभ पांडुलिपीनां परिष्कारकः काशी विद्वत् परंपरायाः अन्यतमः विद्वान् महामहोपाध्यायः वागीश शास्त्री इति अपरनामधेयः आचार्य भागीरथ प्रसाद त्रिपाठी 86 वर्षे स्वकीयान् सहस्राधिक शिष्यान् अनाथीकृत्य शिवलोकं सनाथितवान्। सौम्य वदनः निर्मलवाणी प्रभासकः अद्वितीय मेधा मंडितः विद्वत् वृन्द प्रपूजकः शिष्य हित कल्याण परः सामाजिक सौहार्द मूर्तिः सुललित काव्य प्रातिभः विदेशेषु अतितरां प्रसिद्धिं गतः संस्कृत सेवा व्रत संकल्पः आचार्य वागीश शास्त्री आसीत् भारत राष्ट्र रत्नम्। प्रधानमन्त्रिणा श्री नरेन्द्र मोदिना आचार्य वागीश शास्त्रिणः निधनं संस्कृत जगते अपूरणीय क्षतित्वेन प्रतिपादितं स्वकीये शोक संवेदना पत्रे। तेन लिखितं यत् संस्कृत साहित्ये व्याकरणे काव्ये भाषा विज्ञाने अनुसंधाने भारतीय इतिहासे संस्कृत्यादिषु अनेकेषु विषयेषु
प्रोफेसर वागीश शास्त्रिणा रचिताः संपादिताः च विभिन्नाः ग्रन्थाः अमूल्याः सन्ति। भारत प्रशासनेन शिक्षा साहित्ययोः तदीय योगदानार्थम् अन्यतमेषु विशिष्टालङ्करणेषु राष्ट्रपति सम्मान प्रमाणपत्रं पद्मश्रीः चेति बहुमानम् आसीत् प्रदत्तम्। तावत् एकस्मिन् दिने एव महाप्रयाणयात्रायै निरतो डॉक्टर रमाकांत शुक्लः आचार्य भागीरथ प्रसाद त्रिपाठी वागीश शास्त्री चेति संस्कृत जगतः देदीप्यमान नक्षत्रद्वयम् अवाप्तवत् मार्तंड सायुज्यम् शोक सागरे च निमज्जितः सकल संस्कृत समाजः। वार्तावल्यै सुनीलः जोशी। क्रेडिट स्कोर लो है और क्रेडिट कार्ड चाहिए? कोई नहीं, समझो मिल गया।